पुरातनं जगत्पतिं काशिकापुराणकालभैरवं भजे कालभैरवाष्टकं विचित्रपुं गणेश वंदनां कृत्वा आरम्भं कुर्मः। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। तर्हि गतदिवसे वयं यावत् पठितवन्तः ततः अग्रे चलामः न। अभ्यासाय द्वितीयदिवसं यावत् तत्र ह्यः समाप्तं जातमासीत्। अग्रे इतः एव आरम्भः करणीयः अस्ति। कस्यापि कोऽपि प्रश्नः तु नास्ति? अस्तु। अयोध्या उत्तरप्रदेशे अस्ति। उत्तरप्रदेशः उत्तरप्रदेशे। अयोध्या कुत्र अस्ति? अयोध्या उत्तरप्रदेशः अस्ति। उत्तरप्रदेशे, उत्तरप्रदेशः न, उत्तरप्रदेशे। गंगोत्री हिमालयः अस्ति। गंगोत्री कुत्र अस्ति? हिमालयः कः वदति? हिमालयः न, हिमालये। जो लिखा है वही नहीं बोलना है न, परिवर्तनं कृत्वा वक्तव्यम् अस्ति। गंगोत्री हिमालये अस्ति। आम्। मूर्तिः देवालयः अस्ति। मूर्तिः कुत्र अस्ति? फलं वृक्षः अस्ति। फलं कुत्र अस्ति? वृक्षे अस्मि इति कः वदति? यल्लिखितमस्ति यत्र केवलम् अत्र मध्ये यदस्ति तस्यैव परिवर्तनं कृत्वा वक्तव्यम्। फलं वृक्षः, तर्हि वृक्षे अस्ति। फलं वृक्षे अस्ति। अधुना ये वक्तुम् इच्छन्ति ते हस्तम् उत्थापयेयुः, अहं वदिष्यामि। एकनिमेष। तर्हि विजय दुबे जी, लेखनी कुत्र अस्ति? लेखनी आपणे अस्ति। लेखनी आपणे अस्ति। शिक्षा जैन जी, पुस्तकं स्यूते अस्ति। पुस्तकं स्यूते अस्ति। सम्यक्। पात्रं पात्रे, व्यजनं व्यजने, गृहं गृहे न, एवमेव। तर्हि जलं पात्रे अस्ति। जलं कुत्र अस्ति? दीपाली महोदय वदिष्यति। मूर्तिः कुत्र अस्ति? मूर्तिमन्दिरे अस्ति। सम्यक्। कृष्णा जी, कथा कुत्र अस्ति? कथा पुस्तके अस्ति। मदन काप्रे महोदय, सम्यक्। शोभनम्। राधे राधे बालाजी। मार्जारः कुत्र अस्ति? ऋषिराज, आम् महोदय। वदतु।
मार्जरा गृहे अस्ति। सम्यक् शोभनम्। शालिनी महोदय, कार्यक्रमः कुत्र अस्ति? कार्यक्रमः अत्र दूरदर्शनम्। कार्यक्रमः दूरदर्शने अस्ति। आम्, सम्यक्। अग्रे उपासना सिद्धू जी, एतस्मिन् किमपि एकं वाक्यं वदतु। पात्रे अस्ति। जलं पात्रे अस्ति, सम्यक् शोभनम्। पत्रिका पत्रिकायां, वार्ता वार्तायां, न एवमेव अत्र भविष्यति। तर्हि वार्ता पत्रिकायाम् अस्ति। वार्ता कुत्र अस्ति? पुष्पं कुत्र अस्ति? पुष्पं वाटिकायाम् अस्ति। अर्जुन पंडित जी, वस्त्रं कुत्र अस्ति? अर्जुन जी, अस्तु। मन्ये महादेवस्य जलार्पणं कर्तुं कुत्रापि मध्ये मन्दिरे अस्ति भवान्। अस्तु। दीपाली महोदय, वस्त्रं पेटिकायाम् अस्ति। सम्यक्। विजय दुबे जी, मन्दिरं मथुरायाम् अस्ति। सम्यक्। शिक्षा जैन जी, आभूषणं कपाटिकायाम् अस्ति। सम्यक् शोभनम्। ऋषिराज, शिष्यः पाठशालायाम् अस्ति। सम्यक् उत्तमम्। अब यदा ईकारान्तस्य भवति न, तदपि पठितवन्तः। नदी नद्यां, घटी घट्यां, सूची सूच्यां, न एवमेव। तर्हि मीनः नद्याम् अस्ति। मीनः कुत्र अस्ति? मीनः नद्याम् अस्ति। मीनः नद्याम् अस्ति, सम्यक्। औषधं कुत्र अस्ति? विजय दुबे जी, दीपाली महोदय, औषधं कूप्याम् अस्ति। कूपी कूप्याम्। शिक्षा जैन जी, मसी कुत्र अस्ति? मसी लेखन्याम् अस्ति। उपासना सिद्धू जी, सूची घट्याम् अस्ति। सूची घट्याम् अस्ति। यशा वर्मा जी, गंगा काश्याम् अस्ति। सम्यक्। शालिनी महोदय, यमुना देहन्याम् अस्ति। देहली देहली देहल्याम्। अत्र वदिष्यति राधे राधे बालाजी महोदय। यमुना कुत्र अस्ति? अस्तु। ऋषिराज, यमुना दहेल्याम् अस्ति। देहली देहल्यां, सम्यक् शोभनम्। बालाः वदति किन्तु ये प्रौढाः सन्ति, वृद्धाः ते न वदन्ति। इयमेव समस्या। नाम सम्प्रति काले यथा वदन्ति न, यत् बालानां तथा च वृद्धानां तथैव भवति। तस्मादेव अत्र बालाः वदन्ति तथा पठन्ति वदन्ति च, तथैव वृद्धाः अपि पठन्ति वदन्ति च। किन्तु ये युवानः सन्ति ते शयानाः सन्ति। शयानः न, इदानीं शयनं कुर्वन्तः। वाक्यं न वदिष्यन्ति ते चेत् भाषा न आगमिष्यति। भाषा आगच्छेत् तदर्थं प्रयासः करणीयः। वाक्यं वक्तव्यं। चलतु।
गणेशस्य दिनचर्या गणेशः 5 जागरणं करोति। गणेशः कदा जागरणं करोति? अब अधुना एवमेव गणेशस्य दिनचर्या शीघ्रं शीघ्रम् अत्र पश्यन्तु, अनन्तरम् अहं पृच्छामि। गणेशः कदा दन्तधावनं करोति शिक्षाजी? गणेशः 5:05 दन्तधावनं करोति। उपासना जैन जी, अरे उपासना सिद्धू जी? गणेशः 5:05 करोति। सम्यक्। गणेशः 5:30 योगासनं करोति। गणेशः कदा स्नानं करोति? मदन महोदय। गणेशः 6:06 स्नानं करोति। यदि अत्र कदा अस्ति न, अतः समयः केवलं पृच्छति तदा वादनम्, अत्र भविष्यति वादने 6:30 न, इतने समय में न, अतः 6:30 स्नानं करोति। विजय दुबे जी, गणेशः कदा पूजां करोति? गणेशः 7:00 पूजां करोति। अब एतत्तु अभवत् गणेशस्य दिनचर्या न। गणेशः कदा किं करोति? यथा 8:00 अध्ययनं करोति। गणेशः 10:15 विद्यालयं गच्छति। 4:15 गृहम् आगच्छति। 5:05 क्रीडाङ्गणे क्रीडति। 9:15 दूरदर्शनं पश्यति। 10:00 निद्रां करोति। अब इदानीं भवन्तः वदन्तु यत् कदा किं कुर्वन्ति। यथा तत्र भविष्यति करोति स्थाने करोमि, न क्रीडति क्रीडामि, अथवा अन्यस्य विषये अधुना यदि वक्तुम् इच्छन्ति तथापि वक्तुं शक्नुवन्ति। यत् कः कदा किं करोति, न स्वस्य नामपि वक्तुं शक्नुवन्ति, अन्यस्यपि विषये वक्तुं शक्नुवन्ति। यथा विजयः 8:00 अध्ययनं करोति, न शिक्षा 8:15 वाक्यं वदति। एवमेव वाक्यानि वक्तुं शक्नुवन्ति, न? तर्हि उपासना सिद्धू जी वाक्यं वदतु। गणेशस्य 10:10 विद्यालयं गच्छति। गणेशस्य किमर्थं? गणेशः एतत्तु अस्ति गणेशस्य दिनचर्या, न? भवती अहम् एतावत् उक्तवान्। केवलं ध्यानेन शृण्वन्तु। भाषायाः प्रथमं सोपानम् अस्ति श्रवणं। श्रवणं सम्यक् प्रकारेण कुर्वन्ति चेत् समस्या न भविष्यति। तर्हि विजय दुबे जी, विजयः, शिक्षा जी? अहं 9:30 विश्वविद्यालयं गच्छामि। सम्यक्। ऋषिराज? अहं 4:04 गृहे आगच्छति। गृहम् आगच्छामि, न? स्वस्य कृते अस्ति स्वयमेव, अपने लिए तो आगच्छामि, दूसरे के लिए आगच्छति, न? अहं पुस्तकं पठामि, सः पुस्तकं पठति, अथवा गणेशः पुस्तकं पठति, अहं पुस्तकं पठामि। समयं योजयतु। अहं 7:00 पुस्तकं पठामि, सः 7:00 पुस्तकं पठति। अग्रे चलम्। अद्य श्वः परश्वः एतत् सर्वमपि वयं पठितवन्तः, न? एकवारं किञ्चित् इतोपि अभ्यासं कुर्मः। यथा अद्य रविवासरः, श्वः सोमवासरः, परश्वः मङ्गलवासरः, प्रापरश्वः बुधवासरः। अद्य रविवासरः, ह्यः शनिवासरः, परह्यः शुक्रवासरः, प्रापर्ह्यः गुरुवासरः। अत्र नाम अद्य अस्ति शुक्रवासरः, न? मूलरूपेण, अतः तदनुगुणं वयं वदामः। अद्य शुक्रवासरः, श्वः शनिवासरः, परश्वः रविवासरः, प्रापरश्वः सोमवासरः। अद्य शुक्रवासरः, ह्यः गुरुवासरः, परह्यः
बुधवासरः प्रापर्ह्यः मंगलवासरः। ज्ञातवन्तः सर्वेपि? यतोहि ह्यः पठितवन्तः। तर्हि कः वदिष्यति? हस्तम् उत्थापयेत्। शिक्षाजी वदतु भवती। अद्य शुक्रवासरः, श्वः शनिवासरः, परश्वः रविवासरः, प्रपरश्वः सोमवासरः। अद्य शुक्रवासरः, ह्यः गुरुवासरः, परह्यः बुधवासरः, प्रपर्ह्यः मंगलवासरः। सम्यक्, शोभनम्। अग्रे वदिष्यति यशा वर्मा महोदय। दीपाली जी। दीपाली महोदय। वदतु वाक्यम्। अद्य चिन्तयतु, अद्य अस्ति बुधवासरः। अद्य बुधवासरः, श्वः गुरुवासरः, परवर्ष शुक्रवासरः, प्रप्रवर्ष शनिवासरः, अह सोमवासरः, परहार मंगलवासरः, परप्रहा बुधवासरः। एतावत् शीघ्रतायाः भवती शनैः शनैः वदतु चेत् न, यथा अद्य, श्वः, परश्वः, प्रापरश्वः, अद्य, ह्यः, पर्ह्यः, प्रापर्ह्यः। अत्र हकारः अर्धः अस्ति न, अर्धः हकारः। ऋषिराज जी पठतु बालक। अद्य रविवासरः, श्वः शनिवासरः, परश्वः मंगलवासरः, प्रपरश्वः बुधवासरः। अद्य रविवासरः, ह्यः शनिवासरः, परह्यः शुक्रवासरः, प्रपरह्यः गुरुवासरः। सम्यक्, शोभनम्। पुरातनं यदासीत् अभ्यासं कृतवान् आसीत् वा न? आम् महोदय। अस्तु। मेघः पश्यति। बालिका किं करोति? बालिका पश्यति। बालिकाः मेघः पश्यति। अहं तु एवम् अहं पृष्टवान् केवलं बालिका किं करोति, बालिका क्या कर रही है। बालिका पश्यति। बालिका किं करोति? बालिकाः पश्यति। बालिकाः न, बालिका न, बालिका पश्यति। बालिका किं करोति? बालिका पश्यति। अधुना गच्छति। मेघः मेघं। केवलं भवन्तः अत्र पश्यन्तु, अहम् अग्रे वदिष्यामि। बालिका कं पश्यति? मेघः मेघं। बालिका मेघं पश्यति। मेघः मेघं। बालिका मेघं पश्यति। बालिका किं करोति? बालिका पश्यति। चन्द्रः। बालिका चन्द्रं पश्यति। चन्द्रः चन्द्रं। बालिका चन्द्रं पश्यति। सखी। सखी उपहारः। सखी किं करोति? सखी यच्छति अथवा ददाति। सखी कं यच्छति? सखी उपहारं यच्छति। उपहारः उपहारम्। सा किं करोति? सा लिखति। सा कं लिखति? लेखः लेखं। लेखः लेखं। सा लेखं लिखति। सैनिकः भारतदेशः। सैनिकः किं करोति? वदन्तु, सैनिकः किं करोति? सैनिकः रक्षति।
पहले हम कम पढ़ रहे थे, अब किम, कम और किम कहाँ पर प्रयोग किए जाते हैं? किम अस्ति अत्र किम नाम किम इत्युक्ते क्या न अग्रे आगमिष्यति भवत्याः यः अस्ति न अत्र पश्यतु सैनिकः कं रक्षति न द्वितीया विभक्तेः एकवचनम् अस्ति कम् पुल्लिङ्गस्य तर्हि भारतदेशः पुल्लिङ्गे अस्ति न देशः पुल्लिङ्गे अतः देशं न देशः देशौ देशाः देशं न द्वितीया विभक्ति मध्ये अत्र भवति प्रथमपुरुषैकवचने कम् अथवा देशं बालकं तु तस्मादेव सैनिकः अस्ति चेत् अस्य भविष्यति सैनिकं न तर्हि अत्र तस्मादेव किम् इत्युक्ते क्या कं किसको न सैनिकः कं रक्षति भारतदेशं सैनिकः भारतदेशं रक्षति ज्ञातवती भारतदेशं रक्षति। अब अधुना अभ्यासं किञ्चित् कुर्मः पाठः पाठं पाठः पाठम पाठं श्लोकः श्लोकं मन्त्रः मंत्रं ग्रन्थः प्रश्नः विषयः अध्यायः ग्रामः आपणः प्रकोष्ठः विदेशः देवालयः विद्यालयः वित्तकोशः अब अधुना वयम् अभ्यासं कुर्मः यथा कार्यालयः किं भविष्यति कार्यालयः कार्यालयम् सुरेशः कार्यालयं गच्छति सुरेशः कुत्र गच्छति आपणः आपणं सुरेशः कुत्र गच्छति आपणः न आपणम् सेम यही जब लिखा ही रहे तो फिर अभ्यास की आवश्यकता क्या है ना आपको बदलना होगा रूप जो भी है थोड़ा सा ना जो पहले पढ़ाया गया है उसी रूप में यही नहीं बोलना है जो लिखा हुआ है ना सर्वत्र एवं न भवति अतः तद्ध्यानेन पश्यन्तु वदन्तु च ध्यानेन शृण्वन्ति चेत् दोषः न भविष्यति न शृण्वन्ति तस्मादेव दोषः न कोऽपि आह्वयति कोऽपि किमपि कार्यं करोति प्रातःकाले तु भोजनादिक निर्माणमपि भवति सर्वेषां सर्वासां न तु तस्मात् काश्चन व्यस्ताः भवन्ति तस्मात् समस्या भवितुं शक्नोति किन्तु ध्यानेन तथापि शृण्वन्तु चेत् दोषः न भविष्यति सुरेशः कुत्र गच्छति अब अधुना यः वक्तुम् इच्छति हस्तम् उत्थापयेत् सर्वेपि ज्ञातवन्तः न तर्हि शिक्षा जी विजय दुबे उपासना सिद्धू सुरेशः वित्तकोशं गच्छति यशा वर्मा महोदय सुरेशः पुस्तकालयं गच्छति सिकंदर शती महोदय हस्तम् उत्थापयन्ति चेत् वदन्तु ऋषिराज अन्यथा हम अग्रे
न दास्यामि। सुरेशः चिकित्सालयं गच्छति। चिकित्सालयः, चिकित्सालयम्, आलयम्, आलयः इत्युक्ते गृहं न, तर्हि चिकित्सालयं वदतु, पूर्णं वाक्यं वदतु। सुरेशः चिकित्सालयं गच्छति। चिकित्सालयं वदतु, चिकित्सा लयम, अब चिकित्सालयम, पठनस्य नाम एवमेव भवेत्। यदि पठितुं न शक्नुवन्ति चेत् 2 अक्षरों में या 3 में या फिर 4 में, अधिकतम 4, तो 2 में टूट जा रहा है तो कार्यालयः, कार्यालयम, धीरे धीरे पढ़ेंगे तो कोई दिक्कत ही नहीं होगी ना। विद्यालयः, विद्यालयम, पुस्तकालयः, आप चाहे पुस्तक पर रुके चाहे पुस्तका पर रुके ना, पुस्तकालयम, चिकित्सालयम, ज्ञातवन्तः सर्वेपि? अग्रे चलामः। पुस्तकं, तर्हि यद् नपुंसकलिङ्गे भवति तस्य तु समानमेव रूपं चलति। पुस्तकं तर्हि पुस्तकं न। सा किं करोति? सा पठति। सा किं पठति? पुस्तकं पठति। एषः खादति। एषः किं करोति? एषः किं खादति? फलम् अथवा सेवफलं खादति। बालिका किं करोति? बालिका भोजनं करोति। युवती किं करोति? पिबति। युवती किं पिबति? जलं पिबति। प्रधानमंत्री महोदयः किं करोति? कस्यापि बहु प्रतिध्वनिः आगच्छति। योगासनं करोति। प्रधानमंत्री महोदयः किं करोति? महोदयः योगासनं करोति। अस्तु, अवधुना अभ्यासं कुर्मः। यः वक्तुम् इच्छति हस्तम् अग्रे उत्थापयेत्। बालिका मंदिरं पश्यति। बालिका किं पश्यति? बालिका मन्दिरं पश्यति। अत्र प्रश्नः भवतां भवितुं शक्नोति, यत्र पूर्वमासीत् कं पश्यति न, अत्र भवान् वदति किं, तर्हि नपुंसकलिङ्गे भवति किं, यथा तत् किं न, तत् मन्दिरं, तत् व्यजनं, तत् वायुयानं, तथैव अत्र द्वितीया विभक्ति मध्ये अपि किम् एव भवति। किं के कानि, किं के कानि, तस्मात् अत्र प्रश्नः भविष्यति बालिका किं पश्यति। ज्ञातवन्तः? अत्र पुल्लिङ्गे भवति स्म, तत्र कं न, अत्र पश्यन्तु, दर्शयामि अहम्। अत्र प्रश्नः आसीत् सैनिकः कं रक्षति, किन्तु तत्र अस्ति किं। पुल्लिङ्गे तत्र भवति कं, किन्तु नपुंसकलिङ्गे किम्।
हाँ तर्हि अग्रे बालिका चित्रं पश्यति। बालिका किं पश्यति शिक्षा जयन जी? बालिका चित्रं पश्यति। अग्रे यशा वर्मा महोदय। बालिका चित्रं पश्यति। चित्रं तु दृष्टवती बालिका, अग्रे चलतु। अस्तु विजय दुबे जी। विजय दुबे, भवान् यदि वक्तुं न इच्छति चेत् हस्तं वारं वारं न उत्थापयतु। यः वक्तुं न इच्छति सः हस्तं न उत्थापयेत्। गीता सोलंकी महोदय। बालिका पुष्पं पश्यति। आम सम्यक्। ऋषिराज जी। बालिका व्यजनं पश्यति। आम सम्यक्। बालकः वदति किन्तु ये प्रौढाः सन्ति ते एव न वदन्ति। उपासना जी। कथायां पश्यति। किम? वा- वातायनं पश्यति। हाँ सम्यक्। अस्तु भवत्याः अन्तर्जालिकी समस्या स्यात्। अग्रे अर्जुन पंडित, दीपाली महोदय। कृष्णा जी। बालिका दूरदर्शनं पश्यति। सिकंदर सती। अस्तु न वदिष्यन्ति चेत् मम का। शिक्षा कथा कथाम्। अत्र अस्ति स्त्रीलिङ्गे कथां न, अतः प्रश्नः भवति काम्। शिक्षिका कां पठति, शिक्षिका कथां पठति। स्वच्छता स्वच्छताम्। प्रधानमंत्री महोदयः स्वच्छतां करोति। किम स्थाने ने काम भवेत्। महोदय मम गच्छति। तर्हि प्रधानमंत्री महोदयः काम करोति, प्रधानमंत्री महोदयः स्वच्छतां करोति। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीताम् अथवा गीता गीतां। लतिका गीतां पठति। लतिका कां पठति? अस्तु अग्रे वदिष्यति दीपाली महोदय। हाँ महोदय। लतिका कथायां पठति। कथायां किं कथं वदति भवती? कथा कथां। कथा कथां। आम्। कस्य ध्वनिः आगच्छति? खर्खर खुर्खुर यस्य आगच्छति सः म्यूट् कुर्यात्। सम्यक् प्रकारेण उपविश्य पठन्तु, यदि का अनावश्यक ध्वनिः न आगच्छेत्। शिक्षा जैन जी। लतिका संहितां पठति। लतिका कां पठति? लतिका संहितां पठति। गीता सोलंकी। लतिका पत्रिकां पठति। यशा वर्मा। लतिका कवितां पठति। शुभ अथिया। लतिका सूचनां पठति। सम्यक्। अग्रे मालिनी सम्मार्जनी सम्मार्जनीं। मालिनी सम्मार्जनीं नयति। अत्रापि प्रश्नः तथैव भविष्यति। मालिनी कां नयति? मालिनी सम्मार्जनीं नयति। अग्रे
मालिनी काम नयति ऋषिराज। मालिनी अंकन्याम नयति। अंकनी अंकनीम, नदी नदीम, सूची सूचीम, घटी घटीम न तरी अंकनी अंकनीम। अंकनीम। पूर्णं वाक्यं वदतु। मालिनी कां नयति। मालिनी अंकनीम नयति। आम, सम्यक्, शोभनम्। गीता महोदय। मालिनी कर्तरीं नयति। यशा वर्मा महोदय। मालिनी शोधनीम नयति। शालिनी महोदय। मालिनी द्रोणीं नयति। शिक्षा जैन। मालिनी कूपीं नयति। सम्यक्। अग्रे अस्ति बालकः वेदः वेदं। बालकः कं पठति। बालकः वेदं पठति। धापु चौधरी, बालकः कं पठति। बालकः श्लोकं पठति। श्लोकं पठति। अस्तु, यस्य नाम यदि कस्यापि नाम स्वीकरोमि चेत् सः एव वदेत् न। कृष्णा जी। बालकः मन्त्रं पठति। मदन काप्रे। बालकः पाठं पठति। ऋषिराज। बालकः कथं पठति। कथम नहीं, कथाम। कथा कथाम। बालकः कथां पठति। यदि कथम पठति इति भविष्यति चेत् मतलब कैसे पढ़ता है ना, तो कैसे नहीं पढ़ता है, तर कथाम पठति ना, स्टोरी। वाई रीड्स ए स्टोरी न, तर्हि अत्र कथां पठति न कि कथं पठति। चलतु अग्रे चलामः। भवन्तः सर्वेपि ज्ञातवन्तः न। आम् महोदय। अस्तु। माता दन्तकूर्चः ददाति। माता किं ददाति। ददाति। दन्तकूर्चः दन्तकूर्चम्। अग्रे शुभधिया महोदय, माता कं ददाति। सिकंदर सती। विजय दुबे। माता चस्का ददाति। चस्का। हेलो। जी महोदय, मेरी आवाज जा रही। आगच्छति। माता चस्का ददाति। ऋषिराज सम्यक् वदिष्यति। किं भविष्यति ऋषिराज। माता चपकं ददाति। चपकं न, च षकारः अस्ति। पश्यतु, सप्तमी कक्षायां यः बालकः पठति सः सम्यक् पठति, यः स्नातके पठति सः शुद्धं पठति। ध्यानं भवतः कुत्र अस्ति विजय। ध्यानेन पठतु। यत् पठितवन्तः वयं तस्यैव अभ्यासः अग्रे अस्ति न। स्थालिका स्थालिकां। माता स्थालिकां ददाति। माता पेटिकां ददाति न। माता घटीं ददाति। यत् किमपि माता ददाति न। माता ददाति, पिता ददाति आवश्यकं नास्ति यत् माता एव दद्यात्। कृष्णा जी वदतु वाक्यम्। अत्र दृष्ट्वा एकं वाक्यं वदतु शीघ्रम्। माता पेटिकायां जलं ददाति। पेटिकायां किमर्थं जलं ददाति। अत्र भिन्नम् अस्ति।
ये दोनों वाक्य अलग अलग समझिए, एक लाइन में है। पेटिकायाम जलम न ददाति। क्षम्यता महोदय। हाँ, पेटिका मतलब बॉक्स में, आपकी जो पेटी कपड़ा रखे हैं उसमें जल जल पानी डाल दें। माता एवं करिष्यति वा तर्हि अवत्र पश्यतु वाक्यम माता दंतकूर्चः यदि एवं वदति चेत् दंतकूर्चे घटीं ददाति। ये जो ब्रश है आपको उसमें घड़ी दे दें ना, कथम भविष्यति ना। तर्हि माता केवलं दन्तकूर्चः दन्तकूर्चं, माता दन्तकूर्चं ददाति, माता घटीं ददाति, एवं प्रकारेण अत्र अस्ति। ज्ञातवती? आं महोदय। शिक्षा जी? माता रोटिकां ददाति। अब इदानीं नवीनं वाक्यमपि वक्तुं शक्नुवन्ति। गीता सोलंकी महोदय? आं महोदय। माता बेल्लनीं ददाति। यशा वर्मा जी? मातः लेखनीं ददाति। मातः न, माता। माता लेखनीं ददाति। माता लेखनीं ददाति। दीपाली महोदय? माता वस्त्रं ददाति। माता वस्त्रं ददाति। आवश्यकं नास्ति यत् माता एव दद्यात्। पिता अपि दातुं शक्नोति, तस्मिन् विषये अपि वक्तुं शक्नुवन्ति न, यत् पिता किं ददाति। वयम् अग्रे चलामः। एतावत्पर्यन्तं ज्ञातवन्तः न? जानामि, अहं जानामि। मार्गः मार्गम्, अहं मार्गं जानामि। अहं श्लोकं जानामि। अहं वार्तां जानामि। अहं कथां जानामि। अहं भगिनीं जानामि। अहं गीतं जानामि। तर्हि भवन्तः किं किं जानन्ति तद् वदन्तु न। यथा श्लोकः श्लोकं, गीतं तर्हि गीतं, पुस्तकं पुस्तकम्। अहम् अभिज्ञानशाकुन्तलं पुस्तकम्, अभिज्ञानशाकुन्तलपुस्तकं जानामि। अथवा अहं दीपं जानामि, अहं मातरं जानामि। भवन्तः किं किं जानन्ति तद् वदन्तु न। दीपाली महोदय? दीपाली जी? यशा वर्मा? अहं गीतं जानामि। ऋषिराज? अहं लेखन्यं जानामि। लेखनी लेखनीम्, अहं लेखनीं जानामि। पुनः वदतु वाक्यम्। अहं लेखनीं जानामि। सम्यक्, शोभनम्। शिक्षा जैन? अहं कथां जानामि। गीता सोलंकी महोदय नवीनम् अत्र वाक्यमपि वक्तुं शक्नुवन्ति। अत्र यन्न भवेत् तदपि न। अहं गुजराती भाषां जानामि। आम्। अहम् आङ्ग्लभाषां जानामि। अहं हिंदी भाषां जानामि। अहं संस्कृत भाषाम् अपि जानामि। शोभनम्, उत्तमम्। अन्यः कः वक्तुमिच्छति? धापू चौधरी? अहं रामायणम् अभिज्ञानशाकुन्तलं रघुवंशं च जानामि। अस्तु, बहु किमपि जानाति भवती। सिकंदर सती महोदय? विजय दुबे जी? अहं रामचरितमानस पाठं जानामि। अस्तु, अग्रे चलामः। मालती पठति। मालती किं पठति तस्मिन् विषये वयं जानीमः। मालती कं पठति? मालती पाठं पठति। सम्यक्। अग्रे?
मालती मंत्रं पठति। यशा महोदय सर्वैः साकं मिलित्वा वदतु न, अनन्तरं न। मालती कं पठति? मालती कथं पठति? अस्तु, यः वक्तुमिच्छति हस्तम् उत्थापयेत्। शिक्षा जैन। मालती कथां पठति। यशा वर्मा। मालती नाटकं पठति। विजय दुबे। मालती पुस्तकं पठति। धापू चौधरी। मालती दिनचर्यां पठति। ऋषिराज। मालिनी श्लोकं पठति। श्लोकः श्लोकं सम्यक्। अब अधुना पठितवती न, अब अधुना लेखनं करोति। मालती लिखति। अब मालती किं किं लिखति तद्वदन्तु न। यथा मालती पाठं लिखति, मालती मन्त्रं लिखति न। एवमेव मालती पश्यति, मालती स्मरति न। अत्र वाक्यं पश्यन्तु कथं। देवः अस्ति, बालकः नमति। बालकः देवं नमति। बालकः कं नमति? बालकः देवं नमति। एवं नमति। अग्रे यशावर्मा महोदय वदतु वाक्यम्। बालिका आपणं गच्छति। शिक्षा जैन जी। बालिका दूरदर्शनं पश्यति। न, अत्र पूर्वं तत् समीचीनं वाक्यम्। आपणः अस्ति, अत्र पश्यन्तु। देवः अस्ति, बालकः नमति। बालकः देवं नमति। तर्हि द्वितीयं वाक्यमस्ति आपणः अस्ति, बालिका गच्छति। महोदय बालिका आपणं गच्छति। बालिका आपणं गच्छति। इदानीं समीचीनं। विजय दुबे। युवकः रोटिकां खादति। युवकः रोटिकां खादति। सम्यक्। धापू चौधरी। गीतमस्ति, माता गायति। माता गीतं गायति। सम्यक्। अग्रे वदिष्यति ऋषिराज। शिक्षकं श्लोकं वदति। शिक्षकं न, शिक्षकः। प्रथमः तु शिक्षकः एव न। यथा बालकः, बालिका, युवकः, माता, शिक्षकः समानमेव न। शिक्षकः श्लोकं वदति। पुनः वदतु। शिक्षकः श्लोकं वदति। अग्रे वदिष्यति विजय जी। भगिनी भोजनं पचति। गीता सोलंकी महोदय। छात्रः पुस्तकं पठति। सम्यक्। अग्रे वयम् एकां कथां पठामः न, परिवर्त्य। अत्र मूलरूपेण प्रातिपदिकमध्ये अस्ति, द्वितीया विभक्तौ परिवर्त्य भवन्तः वदन्तु। यथा आरवः ग्रामः गच्छति। तर्हि आरवः ग्रामं गच्छति। आरवः ग्रामं गच्छति न। विजय दुबे जी अग्रिमं वाक्यं। महोदय ग्राम के आगे वाला। अब गांव को चला गया तो फिर से बार बार उसको क्यों बार बार गांव भेजेंगे? तत्र सः महोदय एकं वृक्षं पश्यति। यदि बारं बारं तं ग्रामं प्रेषयिष्यति चेत् आरवः रुष्टः भविष्यति न। तत्र सः एकं वृक्षं पश्यति। शिक्षा नायक। वृक्षः आरवं रक्षति। दीपाली जी किं पृच्छति? भो बालकम् अत्र किं करोति? भो बालकं। बालकः अत्र किं
करोति। न धापू चौधरी, जहां पर यहाँ लाल लाल दिख रहा है कलर या जो भिन्न वर्ण है, केवल वहीं पर परिवर्तन करके बोलना है। वो बालकात् किं करोति स वदति हैं? फलम इच्छामि। ये भो बालक संबोधन में है, अतः भो बालक अत्र किम करोति, सह वदति अहम फलम इच्छामि। वाक्य कैसा है उसको उस हिसाब से बोला जाता है। ठीक, अब ये संबोधन का है तो संबोधन की तरीके से भो बालक अत्र किम करोति सह वदति, समझ में ही नहीं आएगा। आपके बोलने के लहजे से समझ में आना चाहिए कि आप बोलना क्या चाहते हैं। प्रश्न पूछ रहे हैं कि उत्तर दे रहे हैं कि किसी को बुला रहे हैं ना। स्वाभाविक रूपेण भवेत्, अत्र केवलम पठनम नास्ति ना। यथा भो बालक, किसी को बुलाते हैं तो ऐसे बोले ए यहाँ हो, जल्दी जल्दी बोलेंगे तो समझ में ही नहीं आएगा। संबोधन भी है तो एक समयानुसारम तत्र शनैः शनैः वक्तव्यम, येन दोषः अपि न भविष्यति तथा च सम्यक् प्रकारेण। अत्र यथा किं करोति तर्हि प्रश्नवाचकं वत्, अत्र किं करोति, सः वदति अहं फलम् इच्छामि। अग्रे वदिष्यति विजय दुबे जी, वदतु। वृक्षः विशालः अस्ति, अर्वः वृक्षं सिञ्चति। अत्र ऋषिराज भवान् पठतु। वृक्षः विशालः अस्ति, आरवः वृक्षं सिञ्चति। अत्र भवान् विजय जी अरवः पठितवान् आसीत् न, अरवः न आरवः। भवतः अद्य ध्यानम् अन्यत्र अस्ति मन्ये। अस्तु, अग्रे वदिष्यति कृष्णा जी। कृष्णा जी, मदन काप्रे वदतु। आरवः वदति अहं दुग्धं। अरे इतः पूर्वं यदस्ति तद् वदतु न। वृक्षः, आरवः वृक्षं सिंचति। हाँ ये हो गया। अब इसके बाद से अग्रे ततः। महोदय, हम्म, सौ मम परीक्षा अस्ति, अतः अहं पठितुं न शक्नोमि। अस्तु, भवतः कृते परीक्षायै शुभकामना। सम्यक् पठतु, परीक्षायाम् उत्तीर्णः भवतु। अग्रे अपि परीक्षा अस्ति श्वः पर्यन्तं। न महोदय। अस्तु, श्वः अन्तिमा परीक्षा न, तर्हि पठतु सम्यक्, चिन्ता मास्तु। ये जो है इसको भी तो पढ़ेंगे। वृक्षः पुनः पृच्छति भवान् किं किम् इच्छति इति वदतु। आरवः वदति, अहमेव पठामि अन्यथा अत्रैव कालः गमिष्यति। अहं दुग्धं, कन्दुकं, नूतनवस्त्रं, चाकलेहं, पयोहिमं, द्विचक्रिकां, क्रीडनकं च इच्छामि। अब इदानीं भवन्तः सर्वे वदन्तु यत् किं किम् इच्छन्ति, किं खादन्ति, किं पश्यन्ति। गीता सोलंकी महोदय वदतु। अहं नूतना घटी, नूतना शाटिका, नूतना पादरक्षाम् इच्छामि। हाँ, आपने अंतिम वाक्य तो सही बोला, उसके पहले नूतना घटी, पादरक्षा। घटीं आं क्षम्यतां महोदय। अहं नूतना घटीं, नूतना पादरक्षां, नूतना शाटिकां च इच्छामि। एक बार नहीं बोल दिए तो समझ रहे हैं। घड़ी लेने की इच्छा करेंगे तो कोई पुरानी थोड़ी लेगा ना। तत्र बारं नूतन नूतन वक्तव्य आवश्यकता नास्ति। हाँ, ऑलरेडी एक
मैंने महोदय ऐसा वाक्य बोला। अस्तु न एकवारं वदति नहीं, एकवारं नूतनां घटीं न। अब आगे पादरक्षा इत्यादि जो भी है, जैसे क्या है ना, ये रिपीटेशन नहीं होना चाहिए किसी में भी हो भाषा में। महोदय अब एक बार कह दिया आप नहीं, एक बार थोड़ा सा बोधित कर दिए तो समझ गए कि अब किसी का दूसरे का नहीं मिलेगा आपको ना, नया ही मिलेगा। सम्यक शोभनम। विजय दुबे जी, भवान किम इच्छति? ये हाथ आप लोग ऊपर किया करिए तो एकदम तैयार रहा करिए बोलने के लिए ना। शिक्षा जैन जी, अहं द्विचक्रिकाम् इच्छामि। भवती द्विचक्रिकाम् इच्छति, अस्तु। स्कूटी यानम् अथवा आं महोदय, आं महोदय। अत्र तु अहं यत्र वसामि यत्र तु महिलाः अपि बाइक यानं चालयन्ति न, तद्दृष्टि मेरी बहन चलाती है बाइक। सम्यक्। सर्वैरपि चालनीयं, समस्या नास्ति। तर्हि ऋषिराज जी, भवान् किम् इच्छति? अहं फलम् इच्छति। अहं फलम् इच्छामि। अहं फलम् इच्छामि, सम्यक् शोभनम्। दीपाली महोदय, गीता सोलंकी महोदय। अहम् उक्तवती महोदय। अच्छा उक्तवती, अरे तो पुनः वदतु। आम्, अत्र शिवरात्रिपर्वः अस्ति, अत्र अहं दुग्धं फलं च इच्छामि। अस्तु। पर्वः स्थाने अत्र चलति रूप पर्व, शिवरात्रि पर्व अस्ति, अतः दुग्धं फलं वीरफलं च इच्छामि। अस्तु। शिक्षा नायक जी, अहं स्नानं कर्तुम् इच्छामि। अस्तु। राधे राधे जी, बालाजी न वदिष्यति, अस्तु सः महोदय। अस्तु। यशा वर्मा महोदय, अन्तिमं वाक्यं वदतु, अनन्तरं शान्तिमन्त्रम् उक्त्वा विरमामः। अहं नूतन शाटिकाम् आभूषणम् इच्छामि। अस्तु। महिलाः तु नूतन शाटिकाम् इच्छन्ति, आभूषणं। ततः अग्रे अपि किमपि इच्छन्तु न, यथा अहं वृत्तिम् इच्छामि न, नौकरी। अहं प्रशासनिक सेवायां गन्तुम् इच्छामि न, अन्यदपि। भवता ध्वनिः सम्यक् न आगच्छति महोदय। राधे राधे। अहं संस्कृतभाषायां श्रीमद्भागवत प्रवचनं कर्तुम् इच्छामि। शोभनं, करोतु सुखेन। अस्तु, तर्हि वयं शान्तिमन्त्रम् उक्त्वा विरमामः। अनन्तरं यदि कस्यापि प्रश्नः अस्ति चेत् इतः अग्रे वदन्तु। यत् PDF अहं प्रेषितवान् तेन माध्यमेन अभ्यासं कुर्वन्तु। अद्यतनम् अथवा प्रेषयिष्यामि अनन्तरम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः, पुनर्मिलामः, नमो नमः। पुनर्मिलामः, धन्यवादः महोदय। स्वागतं सर्वेषामपि।